सकलानि भूधराणि भवन्ति कज्जला पातरं भवन्ति सागरा वृक्षाणि सकलानि लेखना उर्भियं भवन्ति कागरा सारस्वती आदि भवन्ति भक्ता लेखकं भवन्ति गजाननः तद्यपि महातं न जानन्ति रोमं त्वयमहिमा बेयन्तनाथम् विधि भावशेष नारदादि सारद कथन्ति महिमाना पावन्ति पारम् नेति नेति वदन्ति नित्यम् नालहन्ति अन्ति अनन्ति सारम् ऋषिगणा मुनिवरादि पुङ्गव श्रुतिशास्त्रादिनिगमं पुराणम् सछन्द छन्द गाथा कविजनानि कोविद गायन्ति नित्यप्रति न लभन्ति मर्मम् एकजीह त्वयदासनाथम् किं पारन्ति कथन्ति नामम् पाह पाह शमोपराधम्।